श्रीगुरुभ्यो नमः। हरिः ओम। वैश्वानराय मीळ्हुषे सज्जोषाः कथा दाशेम अग्नजे बृहत् भाः अनूनेन बृहता वक्षथेन उपस्थभायत उपमितन रोधाः मा निन्दत यः इमां मह्यं रातिं देवः ददौ मर्त्याय स्वधावान् पाकाय गृत्साः अमृताः विच्चेताः वैश्वानरः नृत्तामः यह्वः अग्निः सामाद्विबर्हाः महीतिग्मभृष्टिः सहस्ररेताः वृषभः तु विष्मान् पदं न गोः अपगूढं विद्वान् अग्निः मह्यं प्रायित उङ्गिति वोचत मनीषां प्रतान् अग्निः बभसत तिग्मजम्भः तपिष्ठेन शोचिषायः सुराधाः प्राये मिनन्ति वरुणस्य धाम प्रियामित्रस्य चेतातः ध्रुवाणि अभ्रातराः न योषानः विन्ताः पतिरिपाः न जनाजः दुः एवाः पापासाः सन्ताः अनृताः असत्याः इदं पदम् अजनत गभीरम् इदं मे ज्ञे कियाते पावक अमीनते गुरुं भारं न मन्म बृहत् ददाथ दशता गभीरं यह्वं पृष्ठं प्रयासा सप्तधातु तम इत नु येव समना समानम अभिकृत्वा पुनति धीतिः अस्याः ससस्याचरमन् अधिचारु पृष्णेः अग्रे रूपः अरूपितं जबारु प्रवाचं वचसः किं मे अस्य गुहाहितम् उपानिनिके वदन्ति यत् उस्त्रियाणाम् अपवाह इव वरन् पाति प्रियं रूपः अग्रं पदं वेदितिवेः इदम् उङ्गिति तत् मही महाम् अनीकं यत् उस्त्रिया सचात पूर्व्यं गौः हृतस्य पदे अधिदीद्यानं गुहार्घुस्यतर्घु यत् विवेद अधज्युतानः पित्रोः स च आसा अमान्त गुह्यं चारु पृष्णेः मातुः पदे परमे अन्ति सत् गोः वृष्णाः शोचिषाः प्रयातस्य जिह्वा हृतं वोचे नमसा पृच्छमानः तव आशसा जात वेदः यदि इदं त्वम् अस्य क्षयसि यत् विश्वं दिवि यत् उङ्गिति द्रवीणं यत् पृथिव्यां किं नः अस्य द्रवीणं कतः रत्नं वीनः वोचः जात वेदः चिकित्वान् गुहा अध्वानः परमं यत् नः अस्य रेकोपदं न निदानाः अगन्म का मर्यादा भगिना कतः वामम् अच्छागमेम रघवाः न वाजं कदा नः देवीः अमृतस्य पत्नीः सूराः वर्णेन ततनन् उषसः अनिरेण वचसा फल्ग्वेन प्रतीत्येन क्रुधुना अतृपासाः अध ते अग्ने किम् इह वदन्ति अनायुधासाः असाता सचन्ताम् अस्य श्रिये संविधानस्य वृष्णाः वसोः अनीकं दमे आरुजोच वृषात् वसानः सुदुषीकरूपः क्षितिः न राजा पुरवाराः अद्यूत् अध्वरस्य होतः अग्ने तिष्ठ देवत्ता तागिजीयान् त्वं हि विश्वम् अभि असि मन्म प्रवेधसाः चित्तिरिसि मनीषाम् अमूरः होतानि असादि विक्षु अग्निः मन्त्रः विदथेषु प्रचेताः ऊर्ध्वं भानुं सविता इव अश्रेत मेता इव धूमं स्तभायत उपाद्यां यथा सुज्यूर्णिः रातिनी घृताची दक्षिणित देवत्तातिम् उरानः उत उङ्गिति स्वरोः नवजाः न अक्रः पश्वः नुक्ति सुद्धितः सुमेकाः स्तीर्णे बर्हिषि संविधाने अग्नौ ऊर्ध्वः ध्वर्युः जुजुषानः अस्तात् परि अग्निः पशुपाः न होता त्रिविष्टि इति प्रदिवाः उरानः परीत्मना मिताद्रुः इति होता अग्निः मन्द्रः मधुवचाः ऋतवा द्रवन्ति अस्य वाजिनः न शोकाः भयन्ते विश्वा भुवानायत अभ्राट् भद्रात् अग्ने सुअनिक समुद्रक घोरस्य सतः विषूणस्य चारुः न यत् ते शोचिः तमसावरन्त न ध्वस्मानाः तन्वीरेपाः आधुरितिधुः न यस्य सातुः जनितोः अवारि न मातरा पितरा नोचित इष्टौ अध मित्रः न शुद्धितः पावकः अग्निः दीदाय मानुषीषु भिक्षु दिहीयं पञ्चाजीजानन् संवसानाः ससारः अग्निं मानुषीषु भिक्षु उषः बुधम् अथुर्याः न दन्तं शुक्रं सुआसं परशुं न तिग्मं तवात्ये अग्ने हरिताः घृतास्नाः रोहितासः ऋजु अञ्चाः सुअञ्चाः
अरुषासाः वृषाणः अर्जुमुष्काः आदेवतातिम् अह्वन्त दस्माः ये हत्येते सहमानाः अयासाः त्वेषासाः अग्ने अर्चजाः चरन्ति शेनासाः न दुवसनासाः अर्थं त्वस्वनसाः मारुतं न श्रद्धाः अकारी ब्रह्म संविधान तुभ्यं शंसाति उक्तं व्यजाते वि उङ्गितिधाः होतारम् अग्निं मनुषः निषेधुः नमस्यन्ताः उषिजाः शंसम् आयोः अयम् इह प्रथमः धायि धातृभिः होता यजिष्ठः अध्वरेषु ईड्याः यम् अप्नावानः भृगावः विरुचुः वनेषु चित्रं विध्वं विषे अग्ने कदा ते आनुषक भुवात् देवस्य चेतानम् अधाहि त्वाजगृभृते मर्ता सह विक्षु ईड्यं ऋतवानं विच्छेत सम्पश्यन्तः द्याम् इव स्त्रिभिः विश्वेषाम् अध्वराणां हस्कर्तारं दमे दमे आशुं दूतं विवस्वातः विश्वाः यः चर्षणीः अभि आजभ्रुः केतुम् आजवाः भृगावाणं विषे तम इं होतारम् आनुषकचिकित्वां संनिषेदिरे रण्वं पावक शोचशं विजिष्ठं सप्तधामभिः तं शश्वातिषु मातृषु वने आवीतम् अश्रितं चित्रं सन्तं गुहाहितं सुवेदं क्वचित् अर्थिनं ससस्यायत विद्युतासस्मिन् ऊधन् ऋतस्य धामन् रणयन्त देवाः महान् अग्निः नमसा रातः विहावेः अध्वराज सदमित ऋतवा वेह अध्वरस्य दूत्यानि विद्वान् उभे इति अन्तरिति रोदासी इति संचिकित्वान् दूतः ईयसे प्रदिवः उरानः विदुहुत्तारः दिवः आरोधानानि कृष्णं तेजेम ऋषातः पुरः भाः च जिष्णु अर्चिः वपुषाम् इत एकं यत् प्रवीता दधाते गर्भं सद्यः चित् जातः भवासि इत उङ्गिति दूतः सद्यः जातस्य ददृशानम् ओजाः यत् अस्य वाताः अनुवाति शोचिः वृणक्ति तिग्माम् अतसेषु जिह्वां स्थिराचित् अन्नादयते बीजम्भैः त्रिषु यत् अन्नातिषुना ववक्षा त्रिषुं दूतं कृणुते जह्वः अग्निः वातस्य मेलिं सचते निज्जूर्वन् आशुं न वाचयते हिन्वे अर्वा दूतं वः विश्ववेदसं हव्यवाहम् अमर्त्यं यजिष्ठं वृञ्जसे गिरा सः हि वेद वसुद्धितिं महान् आरोधानं दिवः सः वेद देवः आत्मं देवान् ऋतयते दमे दाति प्रियानि चितवसु सः होता सः इत उङ्गिति दूत्यं चिकित्वान् अन्तः ईयते विद्वान् आरोधानं दिवः ते स्याम ये अग्नजे ददाशुः हव्यदातिभिः ये यीं पुष्यन्तः इन्धते ते राजा ते सुवीर्यैः सवांसः विशन्विरे ये अग्ना दधिरे दुवः अस्मे इति राजाः दिवे दिवे संचरन्तो पुरस्पृहः अस्मे इति वाजा सः ईरतां सः विप्राः चर्षणीनां शवासा मानुषीणाम् अतिक्षिप्रा इव विद्युति अग्ने मृळ महान् असीयः ईम् आदेवयं जनम् इहेथा बर्हिः आसदम् सः मानुषीषु दोदभः विक्षु प्रअवीः अमर्त्यः दूतः विश्वेषां भुवत् सः सद्मपरिनीयते होता मन्दः दिविष्टिषु उत पोता निसीदति उत अग्नाः अग्निः अध्वरे उतो इति गृहपातिः दमे उत ब्रह्मा निसीदति वेशीः अध्वरि यताम् उपवक्ता जनानां हव्या च मानुषाणां वेशी इत उङ्गिति यस्य दूत्यं यस्य जुजोषः अध्वरं हव्यं मर्तस्य वोढ्ढावे अस्माकं जोषि अध्वरम् अस्माकं यज्ञम् अङ्गिरः अस्माकं शुनुधि हवं परीते दोदबाहार्थाः अस्मान् अश्नोति विश्वतः येन रक्षासि दाशुषाः अग्ने तम् अद्य अश्वं न स्तोमैः कृतं न भद्रं हृदस्पृशं हृद्यामते ओहैः अधा हि अग्ने कृतोः भद्रस्य दक्षस्य साधोः अर्चिः ऋतस्य बृहतः बभूथ हेभिः नः अर्कैः भवानः अर्वाङ्ग स्वाहा न ज्योतिः अग्ने विश्वेभिः सुमनाः अनीकैः आभिहिते अद्य घिभिः घ्नन्ताः अग्ने दाशेम प्रयाते दिवः न स्तनयन्ति शुष्माः तव स्वादिष्ठा अग्ने संदृष्टिः इदाचित् अह्नः इदाचित् अक्तोः श्रिये रुक्मः न रोचते उपाके घृतं न पूतं तनुः अरेपाः शुचिहिरण्यं तत् ते रुक्मः न रोचत सुधावः कृतं चित् हि स्मसनेमि द्वेषाः अग्ने हिनोषि मर्तात् इत्था यजामानात् ऋतवः शिवानः सख्या सन्तु भ्रात्रा अग्ने देवेषु युष्मेति सा नः नाभिः सदा नेसस्मिन् ऊधन्
भद्रं ते अग्ने सहसिन् अनीकम् उपाके आरोचते सूर्यस्य वृषात् दृशे ददृशे नक्तयाचित् अरोक्षितं दृशे आरूपे अन्नं विसाहि अग्ने गणते मनीषां खं वेपासात् विज्जातस्तवानः विश्वेभिः यत् पवनाः शुक्रदेवैः तत् नहारा स्वसु महाभूरिमन्म तत् अग्ने काव्या तत् मनीषाः तत् उक्था जायन्ते राध्यानि तत् येति द्रवीणं वीरपेशाः इत्था धीये दाशिषे मर्त्याज तत् वाजीवाचं भरः विहायाः भिष्टिकृत जायते सत्यशिष्मः तत् ऋगिः देवज्योतः मजः भुः तत् आशुः जुजुवान् अग्ने अर्वा त्वाम् अग्ने प्रथमं देवयन्ताः देवं मर्ताः मृतमन्द्रजिह्वं देशः कृतम् आविवासन्ति धीभिः दमून संग्रहपातिम् अमूरम् आरे अस्मत् अमातिम् आरे अम्हः आरे विश्वां धोमतिं मित् निप्पासि दोषा शिवः सहसः सूनो इति अग्ने यं देवः आचित् स चासे स्वस्ति यः त्वाम् अग्ने इनधात् यत सृकत्रिहीते अन्नं कृणवात् सस्मिन् अहन् सः सूर्युम्नैः अभियस्तु साक्षात् तवा कृत्वा जातवेदः चिकित्वान् इद्भं यहात् जभरात् शश्रमाणः महः अग्ने अनेकम् आसपर्यन् सः इधानः प्रति दोषाम् उषसं पुष्यन् चिकिं सचते घ्नन् अमित्रान् अग्निः ईशे बृहतः क्षत्रियस्य अग्निः वाजस्य पदमस्य राजः दधाति रत्नं विदते यविष्ठः वि आनुषकमर्त्याय सुधावान् यत् चित् हीत् पुरुषात्राजविष्टा चित्तेभ्यः चक्रम कतचित् आगाः कृधीसु अस्मान् अधीतेः अनागान् वि एनांसि शिष्यतः विश्वाक अग्ने महः चित् अग्ने येन सह भीके ऊर्वात् देवानाम् उत मर्त्यानां मात् सखाजः सदमित दिशाम यच्छातो कायातनाजाय शम्योः यथाह चत वसवः गौर्यं चित् पदीसिताम् अमुञ्चत यजत्राः एवो इति सु अस्मत् मुञ्चत वि अम्हः प्रातारि अग्ने प्रातरं नः आयुः प्रति अग्निः उषसाम् अग्रं मुख्यत विभातीनां सुक्मनाः रत्नध्येयं यातम् अश्विना सुकृताः दुरोणम् उत सूर्याः ज्योतिषा देवः येति ऊर्ध्वं भानुं सविता इव अश्रेत द्रप्सं दविद्धत गो इषः न सत्त्वा अनुव्रतं वरुणः ऊर्ध्वं भानुं सविता देवः अश्रेत द्रप्सं दविद्धत गो इषः न सत्त्वा अदो व्रतं वरुणः यन्ति मित्रः यत् सूर्यं दिवि आरोहयन्ति यं सीम् अकृण्वन् तमसे विपृच ध्रुवक्षेमाः अनावसन्तहार्थं तं सूर्यं हरिताः सप्त यह्वीः स्पशं विश्वस्य जगातः वहन्ति वहिष्ठेभिः विहरन् जासीतं त्वम् अवाव्ययन् असीतं देववस्म दविद्वतः रश्मयाः सूर्यस्य चरम इव अव अधूतमः अपसु अन्तरिति अनायतः निबद्धः कथा अयं यङ्ग उत्तानः अवापद्यते न कजायाति स्वधजाकः ददर्श दिवः स्कम्भः संवृतः पातीनाकं जातवेदाः अख्यात देवः रोचमानाः महाभिः आनासत्यागायार्थेन इमं यज्ञम् उपानः जातं वत्स ऊर्ध्वं केतुं कृण्वन् विसूर्याः रश्मिभिः चेकितानः आवहन्ति अरुणीः ज्योतिषा अगात् मही चित्रा रश्मिभिः चेकिताना प्रबोधयन्ति सविताया देवी उषाः याति सुगिजार्थेन प्रबोधयन्ति सुविताया देवी उषाः ईयते सुगिजार्थेन आवहन्ति अरुणीः ज्योतिषा प्रबोधयन्ति सुविताया देवी उषाः याति सुगिजार्थेन आवां वहिष्ठाः इह ते वहन्तु रथाः अश्वासः उषसः विउष्टौ इमे हि वां मधुपेयाय सोमाः अस्मिन् यज्ञे वृषणामादयथाम् अग्निः होता नः अध्वरे वाजी सन् परिनीयते देवः देवेषु यज्ञिजः परिविष्टि अध्वरं याति अग्निः रथिः इव आदेवेषु प्रयाः दधात् परिवाजपतिः कविः अग्निः हव्यानि अक्रमीत् दधात् रत्नानि दाशुषे अयं यः सञ्जाये पुरः देववाते संविद्यते जुग्मान मित्रदम्भानः अस्याघवीरः ईवातः अग्नेः ईशीत मर्त्याः चिग्मजम्भस्य मिर्हुषाः तम् अर्वन्तं न सानसिम् अरुषं न दिवः शिशुं मनमृज्यन्ते दिवे दिवे बोधात् यत् माहरिभ्यां कुमारः सह देव्यः अच्छा न हूतः उत अरम् उत त्यागचता हरि इति कुमारात् सह देव्यात्
प्रयाता सद्यः आदते एषः वामदेवोऽश्विना कुमारं सह देव्यः एषः वामदेवोऽश्विना कुमारः सह देव्यः दीर्घ आयुः अस्तु सोमकः तम् इवं देवोऽश्विना कुमारं सह देव्यं दीर्घ आयुषं कनोतन आसत्यः यातु भगवान् ऋजीषि द्रवन्तो अस्याः राजः उपानः तस्मै ते अन्धाः सुषुमदक्षं इह अभित्तं करते ज्ञानः अवास्य शूर अध्वानः न अन्ते अस्मिन् नः अद्य सवाने मन्दद्धिः शंसाति उक्थम् उशना इव वेदाः चिकितुषे असुर्याय मन्मे कविः न निन्यं विदधानि साधन् वृषायत सेकं विपिपानः अर्चात् दिवः इत्था जीजनत सप्तकारून् अह्नाचित् चक्रुः भगिना गुणन्ताः स्वाहायत वेदि सुदृशेकम् अर्कैः मही ज्योतिः रुरुचुः यत् हवस्तोः अन्धातमांसि दुधिता विचक्षे नृभ्यः चकार नर्तामः अभिष्टो ववक्षे इन्द्राः अमितं वृजीषि उभेति आपप्रो रोदासि इति महेत्वा अतः चितस्य महिमा वीरेचि अभियः विश्वा भुवन बभूव विश्वानि शक्रः नर्याणि विद्वान् अपहादिरे च सखिभिः निक्कामैः अस्मानं चितये बिबिदुः वचाभिः व्रतं गोमन्तम् उषितः विववृदिति ववृः अपः व्रतं वव्रवां सम्परा अहन् प्र आवतते वज्रं पृथिवी सच्चेताः प्र अर्णांसि समुद्यानि ऐनोः पतिः भवन् शवासा शूर धृष्णो इति अपहायत द्रिं पुरहुत दर्दाः आविः भवत् सरमा पूर्व्यं ते सः नः नेता वाचं आदर्शि भूरिं गोत्रार्जन्नङ्गीरःभिघ्नानः अच्छा कविं नर्मणः गाः अभिष्टो स्वाहा सातामघवन्नाधामानम् ऊतिभिः तम् इशनः दिम्नहूतोनि मायावान् अब्रह्मादस्युर्त आदस्य घामनासा जाहि अस्तं भवात् ते कुत्साः सख्ये निक्कामः स्वेयो नूनि सततं सरूपावि वां चिकित्सत ऋतचितः नादि यासि कुत्सेन रथम् अवस्युः तोदः वातस्य हर्योः ईशानः ऋज्रावाचं न गद्यं युयूषन् कविः यत् अहन् पार्याय भूषात् कुत्साय शुष्णम् अशुषं निबर्हिः प्रपित्वे अह्नः कुजावं सहस्रा सद्यः दस्यो न प्रामृण कुत्सेन प्रसूराः चक्रं रहतात् अभिके तं पिप्रं मृगाजं शोषवांसं मृजिष्वाने वैदथिना जारन्धीः 50 कृष्णानि वपः सहस्रा अत्कं न पुरः जरिमावि दर्दरिति दर्दः सूराः उपाके तन्वं दधानः वीयते ते चेति अमृतस्य पर्पः मृगः न हस्तीतवीशीम् उशानः सिंहः न भीमः आयुधानि बिभ्रात् इन्द्रं कामाः वसुयन्ताः अग्मन् स्वाहा मीळ्हेन सवाने चकानाः शवस्यवाः शशमानासाः उक्थैः ओकाः न रन् श्रवस्यवाः शशमानासाः उक्थैः ओकाः न रन्वा सदृशी वा पुष्टिः तम् इत वः इन्द्रं सुहवं हुवेम यः ता चकार नर्या पुरूणि यः मा वात जरित्रे गद्यं चित् मक्षुवाजं भराति स्पार्ह राधाः तिग्मायत् अन्तः अशनिः पताति कस्मिन्नचित् शूरमुखे जनानां घोरायत् र्यसंवृतिः भवाति अधः स्मनः तन्वाः बोधिगोपाः भुवाः अविता वामदेवस्य धीनां भुवाः सखा वृकः वाजसातु त्वामनुप्रमातिम् आजगन्म शंसाः जरित्रे विश्वधास्याः एभिः इन्द्रभिः इन्द्रताजभिः तामगवातभिः मघवन् विश्वे आजौ त्यावाः न जिम्नैः अभिसन्ताः अर्यः क्षपः मदेम शरदाः च पूर्वीः एव इत इन्द्राय वृषभाय वृष्णे ब्रह्म अकर्म भृगावः न रथं नोचित यथा नः सख्याभियोषात् असात् नः उग्रः अवितात् नुपाः नो स्तुतः इन्द्र नो गृणानः इशं चरित्रे नद्याः न पीपेरिति पीपेः अकारीत हरिवः ब्रह्मनव्यं धिया स्याम रथ्याः सदा साः तुभ्यं क्षाः नोक्षत्रं ब्रह्मणा मन्यताद्योः त्वं वृत्रं शवासा जघन्वान् सृजः सिन्धून् अहीना जग्रसानान् तवात्युषः जनीमन् रेजताद्योः रेजत भूमिः भिगसा सस्यामन्याः घायन्ता सुभ्वाः पर्वता सह आर्दन् धन्वानि सरयन्ते आपाः भिन्नते गिरिं शवासा वज्रम् इष्णन् आविः कृण्वानः सहसानः ओजाः वधीत वृत्रं वज्रेण मन्दसानः सरन् आपाः जवासा हतवृष्णीः सुवीराः ते जनिता मन्यताद्योः इन्द्रस्य
कर्ता स्वपाहत्तमः भूत् यः यीं जजान सूर्यं स्ववज्रं मनापाच्युतं सदा सः न भूम यः एकाः इति च विजाति प्रभूम राजा कृष्टीनां पुरुहूतः इन्द्राः सत्यम् एनं मनो विश्वे मदन्ति रातिं देवस्य गृह्णतः मुखो नः सत्रा सोमाः अभवन्नस्य विश्वे सत्रा मदासः बृहतः मदिष्ठाः सत्रा अभवः वसुपतिः वसूनां तत्रे विश्वाः अधिथाः इन्द्रकृष्टिः तम् अथ प्रथमं जायमानः अमे विश्वाः अधिथाः इन्द्रकृष्टिः तं प्रति प्रवताः आशयानम् अहिं वज्रेण मघवन्न विवृष्टः सत्राहनं ददृशिं तुम्रम् इन्द्रं महाम् अपारं वृषभं वज्रं हन्तायः वृत्रं सनीता उत वाजं दाता मघानि मघवा सुराधाः अयं वृताः चातयत् समईचीः यः आदिशो मघवा शृण्वे एकाः अयं वाजं भरतीयं स्नोति अस्या प्रियासाः सख्ये स्याम अयं शृण्वे अधाजयन् उत घ्नन् अयम् उत प्रकृणुते गिधागाः यथा सत्यं कृणुते मन्यम् इन्द्राः विश्वं दृढं भगते ये जात अस्मात् सम इन्द्राः गाः यदा सत्यं कृणुते मन्यम् इन्द्राः विश्वं दृढं भगते ये जात अस्मात् सम इन्द्राः गाः अजगत् सं हिरण्यासम् अश्विया मघवायः पूर्वीः एभिः इन्द्रेभिः इन्द्रत्वाजभिः त्वा मघवातभिः मघवन् विश्व सम इन्द्राः गाः अजगत् सं हिरण्यासम् अश्विया मघवायः पूर्वीः एभिः इन्द्रेभिः इन्द्रत्वा एभिः इन्द्रेभिः नृत्तामहास्य शाकैः राजः विभक्ता संभरः च वत्साः कियात् स्वित इन्द्राः धीति मातुः कियात् पितुः जनितुः यः जजान यः अस्या शुष्मं मुखैः यर्ति वाताः न जूतः स्तनगातभिः अभ्रैः क्षीयन्तं तं क्षीयन्तं कनोति इयर्ति रेणुं मघवा समोहं भञ्जनुः अश्नीमान् इव द्यौः उत स्तोतारं मघवा वसूधात् अयं चक्रम् इशनत् सूर्यस्यानि एताशं रीडमत् सस्रमानम् कृष्णः यीं जुहुराणः जिघर्ति त्वचः बुद्धिर्जासः अस्य योनो असिज्ञां यजामानः न होता गव्यन्ताः इन्द्रं सख्याय विप्राः श्वयन्ताः वषाणं वाजयन्तः जनियन्ताः जनिदामक्षेत ऊतिम् आच्च विजामः अवतेन कोशं त्रातानः बोधिदृशानः आपिः अभिख्याता मर्डिता सौम्यानां सखा पिता पितृत्तामः पितॄणां कर्ता यीम् उङ्गिति लोकम् उशते वजाधाः सखीयताम् अविता बोधि सखा ज्ञानः इन्द्रस्तवते वजाधाः वयं हि आते चक्रम सब्बाधाः आभिः शमीभिः महयन्तः इन्द्र स्तुतः इन्द्राः मघवायतः वृत्रा भूरीणि एकाः प्रतिनिहन्ति अस्या प्रियः जरिता यस्य शतमन्नकीः देवाः वारयन्ते न मर्ताः एव नः इन्द्राः मघवा विरप्शीकरात् सत्याचर्हनिधृत अनर्वा तं राजा जनुषां देहि अस्मैति अधीश्रवाः माहीनं यत् जरित्रे अयं पन्थाः अनुवित्तः पुराणः यताः देवाः उत अजायन्त विश्वे अताः चित् आजनिशिष्ट प्रवृद्धः मा मातरं ममुजापत्ता वे करितिकः न अहम् अताः निः अजदुःगः एतत् तिरश्चता पार्श्वात् निगमानि बहूनि मे अकृता कृत्वानि युद्धयितेन संत्वेन पृच्छैः परायति मातरम् अनुअचष्ट न अनुगानि अनुनुगमानि त्वष्टुः गृहे अपिपत् सोमम् इन्द्राः शतधन्यं चम्वोः सुतस्य किं सहार्धगगनवत् जं सहस्रं मासः जभर शतदाः च पूर्वीः न हि नु अस्य प्रतिमानम् अस्ति अन्तः जातेषु उताय जनित्वाः अवद्यम् इव मन्यमाना गुहा कः इन्द्रं माता वीर्येण निकृष्टम् अथ उत स्तात् स्वयम् अत्कं वसानः आरोदासि इति अपृणात् जायमानः एताः ऋषन्ति लला भवन्ति ऋतवारीः इव संक्रोशमानाः एताः विपृच्छा किम् इदं भनन्ति कम् आपाः द्रिं परिधिं रुचन्ति किम् उङ्गिति स्थितस्मि निविदाः भनन्त इन्द्रस्य अवद्यं दिदिशन्ते आपाः मम एतान् पुत्रः महता वधेन वृत्रं जघन्मान् असजत् विसिन्धून् मम त च न त्वा युवतिः परा आस कुशवा जगार मम त चित् आपाः शिशावे ममृद्युः मम त चित् इन्द्राः सहसा उत अतिष्ठत् मम त च न त मघवन् विंसः विविद्धान् अपाहनु इति जघान अध निविद्धः उत्तारः बभूवान् शिदाः दासस्य सम्पिनक वधेन
घृष्टिः ससुवत्स्थवीरं तवागाम् अनादृश्यं वृषभं तुम्रम् इन्द्रम् अरीळ्हं वत्सं चरथाय माता स्वयं गातुं तन्वे इच्छमानम् उत माता महिषम् अनु अवेनत् अमीति त्वा जहति पुत्रदेवाः अथ अब्रवीत् वृत्रम् इन्द्राः हनिष्यन् सखे विष्णु इति वित्तरं विक्रमस्व कः ते मातरं विधवाम् अचिकृत शयं कः ते मातरं विधवाम् अचक्रतत् अचक्रत कः ते मार्डीके आसीत् कः ते देवः अधि मार्डीके आसीत् यत् प्रक्षीणाः पितरं पादगृह्य अवर्त्याशुनाः आन्त्राणि पेचे न देवेषु विविधे मर्डितारम् अपश्यं जायाम् अमाहीयमानाम् अधामेष्येनः मधु आजभार एव त्वां हरिः ओम्।